हरिः ओम्। हरि ओम्। हरिः ओम् श्री गुरुभ्यो नमः। हरिः ओम्। देवो देवोत्तम देवता सार्वभौम अखिलाण्ड कोटि ब्रह्माण्ड नायक ऋषि गणपत्या सच्चिदानंद आत्मन यजुर्वेद प्रिया यजुर्वेद सेवा मम धारया। श्री गुरुभ्यो नमः। हरि ओम्। गणानाथ गणपते गुणहवामहे प्रियाणां प्रियापते गुणहवामहे निधिनाथ निधिपते गुणहवामहे वसो मम पावकानः सरस्वतीर्वाजे विर्वाजिनेवते यज्ञं वष्टो धियावासः चोदायत्रे सोर्वानाद्येतान्ते सुमाती नाम यज्ञं दधे सरस्वती महो अर्णः सरस्वती प्रजेतयति केतुना धियो विश्वाभिराजते प्रणो यच्छातर्यमा प्रकोसा प्रसरस्वते प्रभागते वेदादात्मनः। श्रीगुरुभ्यो नमः। हरि ओम्। नमस्ते रुद्रमन्यव उदोदा ईशावे नमः बाहुभ्यामुदाते नमः यादे रुद्र शिवातनोरघोरपापकासने तया नस्तनुवा सन्त माया गिरिसन्त विजाकसिः यामे गिरिसन्त हस्ते विवर्चस्तावे शिवागिरे तदान् कुरु माहि घोषे कुरु संव्यवात शिवेन वचसा त्वा गिरिसाक्षा वदामसि यथा नः सर्वं विद्यागाताय धर्मस्वमना आसात अध्यावचादादेवगता प्रथमो दैभ्यो अभितका अहितुश्च सर्वाण्यं यच्छर्वाश्रयादो धान्यो धराति पराशुरः अश्वयस्ताम्रो आरुण उदा भद्रस मङ्गलाः यदीन रुद्रा अमितो दिव्यो श्रीता सहस्रशोभै सा गुहेण ईमहे तसो यो सर्वतिर्नीलं विलोहितः उतै नमो गोपा अद्रुसन्नतोषामृहार्य सदृष्टहृदयातिनः नमोऽस्तु नीलग्रीवाय च सहस्राख्याय मिलुषे अथो ये अस्य सत्त्वानो भक्तेभ्यो परं नमः प्रमोच धन्वानस्त्वामुवायोरान्योर्याम याश्च ते हस्त ईशवः परात भगवो भव वीर्यन्धनोपवर्तिनो विशल्यो बाणवाउत अनेशन्दस्य या ईशव आहुरस्यानि परिते धन्वानो हेतिरसमान् रोणगतो विस्तृताः अथो या ईशो दिशोदैतस्पराणागताय नमः नानामहन्तमतमाना अर्भकमान उच्यन्तमतमान उच्येताम मानवधीर्पितरं नोत मातरं मानः प्रियस्तनो रुद्रवीरिसः मानस्तो केतना ये मान आयोषि मानो गोसु मानो अश्वेश्वरीरिसः मानो वीरान् रुद्रभामिनो बधिर्हविष्मन्तः मित्रा हवामहे। श्रीगुरुभ्यो नमः। हरिः ओम्।